स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयना कुमुदाकारकौमुदी भक्तहारतमोपेतभानुमद्भानुसन्तति शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा महोत्सरा चिच्चेतनारूपा जडशक्ति जडात्मिका गायत्री व्याहृति सन्ध्या द्विजवृन्दविषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीमा महिमा नित्यगुणमदशालिनी मदपूर्णितरक्ताक्षी मदपाडकण्डलोः चन्दनकृतपवित्राङ्गी साम्बेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनादाम्बा पुष्टिपुष्टिर्मदिधृतिः शान्ति स्वस्ति मदीकान्ति नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रशोभना सुरनायिका कालदण्डी कान्तिमती शोभिनी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धि चक्रनिलया रक्तवर्णाचलोचना खट्वाङ्गादिप्रजनना वदनैकसमन्विता आयशानप्रिया स्पर्शा पशुलोकभयङ्करी अमृतादिमहाशक्ति समृद्धादापरीश्वरी अनागताब्जनिलया श्यामा भावदनप्रिया वंशोज्ज्वलाक्षमाला रुचिरसंस्कृत कालरात्र्यादिशुद्धोदनप्रिया महावीरेन्द्रभरदा राकिन्यम्बास्वरूपिणी मणिपूराभ्यनिलया वदनत्रयसंयुता वज्रायुतायुधोपेता धामव्याधिपरावृतः अम्बास्वरूपिणी स्वादीक्षाणां भुजगदा चतुर्वक्कर्मनोहरा शूलाख्यायसम्पन्ना पीतवर्णा अधिकर्विता मेधोनिष्ठा मधुप्रीता भङ्गिन्यादिसमन्विता दध्यन्ना सप्तक्रिया काकिनी रूपधारिणी मूलाधारानुजारूढा वंशवत्सादिसंसिता अङ्कुशादिप्रकरणा वरदादिनिषेविता मुद्गौना सप्तशिक्षा काकिन्यम्बास्वरूपिणी स्वादिष्टविनया शतान्ना मज्जा संसा अंसवदि मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनी रूपतारिणी सगस्रतलभद्मस्सा सर्वबन्धोपशोभिता सर्वायुधरा सख्यसंसिता सर्वतोमुखी सर्वोदनप्रियचित्ता याकिन्यम्बास्वरूपिणी स्वाधा स्वदा मधिर्मेधा स्तुतिस्पृणुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यस्वर्णकीर्तना पुलोमजातिधा बन्धमोसनी बन्धुरालका विमर्शरूपिणी विद्या वियधादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी सर्वव्याधिप्रशमनी कात्यायिनी कालतन्त्री कमलाक्षी निषेविता ताम्बूलावृतमुखे तारिणी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्ययुक्ता भक्तिनिधिर्नयन्द्री निखिलेश्वरी नैत्र्यादिवासनालाभ्या महाप्रेयसाक्षिणी पराशक्ति परानिष्ठा प्रज्ञानघनरूपिणी माध्वी मानलसा मुक्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणालमृतोगता महनीया महासाम्राज्यकारिणी आत्मविद्या महाविद्या श्रीविद्या कामसेविका श्रीषोडशाक्षरी विद्या त्रिकोणा कामकोटिका कटाक्षकिङ्करीभूतकमला कोटिसेविका शिरस्थिता चन्द्रनीपा बालस्येन्द्रधनुष्प्रभा हृदयसारविप्रख्या त्रिगुणान्तरदीपिका दाक्षायिणी दैत्यहन्त्री दक्षयज्ञविनाशिनी परान्दोलितधिष्ठाक्षी सरघासाज्वलन्मुखी गुरुमूर्ति गुणनिधि गोमाधा उपजन्बभूव। देवेशी दण्डनीतिष्ठा तगरागास्वरूपिणी प्रतिपन्मुख्यरागान्धतिमण्डलपूजिता कलात्मिका कलानादा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावना कृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्य कैवल्यपददायिनी श्रीचण्डी त्रिपुरेश्वरी सिन्दूरतिलकान्विता उमा सत्यतत्त्वा वरदा वागदीश्वरी ध्यानगम्या परिचेद्या ज्ञानदा ज्ञानविग्रहा संवेदान्त संवेद्या सत्यानन्दस्वरूपिणी लोपामुद्राक्षिधा लीला कुप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विद्यार्थी वेद्यवर्जिता योगिनी योगता योग्या योगानन्दा युगन्धरा इच्छाशक्ति क्रियाशक्ति ज्ञानशक्तिस्वरूपिणी सर्वावतारा सुप्रतिष्ठा सदशत्रुपतारिणी अष्टमूर्ति अजाजैत्री लोकयात्रा विदायिनी एकाकिनी भौमरूपा निर्द्वैधा द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी जगति ब्राह्मी ब्राह्मी ब्रह्मानन्दा बलिप्रिया आशारूपा जगत्सेना भावा भावविवर्जिता सुखाराध्या सुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यधायिनी राज्यवल्लभा राजकृपा राजबीजनिवेशितनिजाश्रिता कौशलक्षी कोशनादा चतुरङ्गपरेश्वर दायिनी सत्यछन्दा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वात्मदात्री सावित्री सच्चिदानन्दरूपिणी सर्वमोहिनी सरस्वती शास्त्रमयी उमाम्बारूपिणी रूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कला आनन्दकलिका प्रेमरूपा प्रियङ्गरी नामपारायण प्रीता नद्यविद्यानरेश्वरी नित्या जगदधिष्ठाना मुक्तिदा मुक्तरूपिणी हास्यप्रिया लैकरी लञ्जारम्भादिवन्दिता भगदा सुधा सृष्टिपापारण्यतवानला दौर्भाग्यदूलबाधूला जरात्मान्तर्विप्रभा वाक्याब्धिचन्द्रिका भक्तचित्तकेशी जनार्दन रोगपर्वततम्बोली मृत्युदारकुदारिकः माहेश्वरी महाकाली महाक्रासा महासना अपर्णा चण्डिका चण्डमुण्डा शरणिशोधिनी शराक्षरात्मिका सर्वलोकेषु विश्वदारिणी त्रिभद्रदात्री सुभका त्र्यम्बिका त्रिगुणात्मिका सर्वा भवत्कथा शुद्धा जपा पुष्पनिभा ओजोवदी त्रिधरा यज्ञरूपा प्रीवृता दुराराध्या दुरादशा पावनी कुसुमप्रिया कुसुमप्रिया वीराराध्या विराडरूपा विरजा विश्वतोमुखी प्रत्यरूपा पराकाशा प्राणसा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी रत्नराजदूः त्रिपुरेशी जयसेना मित्रैकुन्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कबर्दिनी कलामाला कामभिक्कामरूपिणी कलानिधि काव्यकला रसज्ञा रससेविः पुष्पपुराधना पूज्या पुष्करा पुष्करेशना परञ्ज्योति परन्दाम परमाणु परात्परा पाशकस्सा पाशसन्त्री परमन्त्रविवेदिनी मूर्ता मूर्ता नित्यधृता मुनिमानुषकंसिका सत्यवृत्ता सत्यरूपा सर्वान्तर्यामनीषदी ब्रह्माणि ब्रह्मजननी बहुरूपा सुदाक्षिदा रसवत्री प्रशान्ताज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशक्तिरूपिणी विशृङ्खला विविक्तस्था धीरमादाव्यक्रसूः। मुकुन्दा मुक्तनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगन्नी भवच्चक्रप्रवर्तिनी मन्त्रसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैपभावन्नरूपिणी जन्ममृत्युजरागस्य जनविश्रान्तिदायिनी सर्वोपषदुत्कृष्टा शान्तियतिकलात्मिका गम्भीरा गगनान्दस्या गर्भिता गानलोल्पा कल्पनारहिता कान्दा कान्दा काष्ठात्तविग्रहा कार्यकारणा निर्मुक्ता कामकेलितरङ्गिता कनकनकतारङ्गा लीला विग्रहतारिणी अजाक्षयविनिर्मुक्ता मुक्ता क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुर्लभा त्रिये त्रिवर्गनिलया कृष्णा त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः संसारभङ्गनिमग्नसमुद्रणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वप्रासा विद्रुमापा वैष्णवी विश्वरूपिणी निलया कूटस्या कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कम्यानादरूपिणी विज्ञानकरणा कल्या विदत्ता दैववासना तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्या वसव्यमार्गस्वा सर्वाभक्तिनिवारिणी स्वस्वा स्वभावमधुरा धीरा धीरसमर्पिता चैतन्याद्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदोदिष्टा करुणादित्यबादला दक्षिणा दक्षिणाराध्या सरस्मेरमुकाम्बुजा कौलिनी केवला नर्गकैवल्यपददायिनी सोऽस्रप्रिया श्रुतिमती श्रुतसंसदवैभवा मनस्वनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगदात्री विशालाक्षी विरागिणी प्रकल्पा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्या वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमाञ्चादिसायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वते शाश्वते सर्वदा शम्भुमोहिनी धराधरसुधा धन्या धर्मनी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता समात्मिका बन्धुककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी स्वेषाढ्या स्वासिनी स्वासिन्यार्चनप्रीता शोभना शुद्धमानसा बिन्दुदर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा शिवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानध्येयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिकोणाम्बा त्रिकोणता वाञ्छितार्थप्रदायिनी अभ्यासादिशयज्ञाद सदात्मातीतरूपिणी अव्याजकरुणामूर्ति आज्ञानभान्वतीपिका आबालगोपविदिता सर्वानिरङ्गशासनः। ओम श्री चक्राजन्या श्रीमत्त्रिपुरसुन्दरी श्रीचक्रराजया श्रीमत्त्रिपुरसुन्दरी श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। ओम श्री सदाशिवशक्ति ललिताम्बिका एवं श्रीललिता दिव्यनाम सहस्रनामं।